ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयते। अथ त्रयोविंशोऽध्यायः। मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वी पतिमिङ्गितगोविदः नित्यं पर्यचरत प्रीत्या भवानेव भवं प्रभु। विश्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया च भोः। विसृज्य कामं दम्भं च द्वेषं लोभमगं मदम् अप्रमत्तोद्यता नित्यं तेजीयां समतोषयत्। स वै देवर्षिवर्यस्तां मानवीं समनुव्रतां दैवाद्गर्यसा पत्यो राशासानां महाशिषः। कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितः कृपया ब्रवीत्। कर्दमोवाच तुष्टोऽहमद्य तव मानविमानदायाः शुश्रूषया परमया परया च भक्त्या। यो देहिनामयमतीव सुहृत्स्वदेहो नावेक्षितः समुचिता क्षपितुं मदर्थे। ये मे स्वधर्मनिरतस्य तपः समाधि विद्यात्मयोगविजिता भगवत्प्रसादाः तानेव ते मदनुसेवनया वरुद्धान् दृष्टिं प्रपश्य पितराम्यभयानशोकान्। अन्ये पुनर्भगवतो भ्रुवौद्विजृम्भा विभ्रंशितार्थरचना किमुरुक्रमस्य। सिद्धासि वंशविभवान् निजधर्मदोहान् दिव्यान् नरैर्दुरधिगान् नृपविक्रियाभिः। एवं ब्रुवाणमबलाखिलयोगमाया विद्या विचक्षणमवेक्ष्य गताधिरासीत्। सम्प्रश्रय प्रणयविह्वलया गिरेशत् व्रीडावलोकविलसद्दसिताननाः। देवहूतिरुवाच राद्धम्बता द्विजवृषे तदमोघयोग मायाधिपे त्वयि विभो तदवैमि भरतः। यस्तेऽभ्यदाय समयः सकृदङ्गसङ्गो भूयदगरीयसि गुणा प्रसवः सतीनां। तत्रेति कृत्यमुपशिक्ष्य यथोपदेशम् येनैः समे कर्षितोऽतिरिरंशयात्म। सिद्धेत ते कृतमनोभवदर्शिताय दीनशतधीश भवनं सदृशं विचक्ष्व। मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्दमो योगमास्थितः विमानं कामगं क्षत्तस्तर्येवाभिरचीकरत्। सर्वकामातुकं दिव्यं सर्वरत्नसमन्वितं सर्वर्ध्योपचयोदर्कं मणिस्तम्भैरुपस्कृतं दिव्योपकरणोपेतं सर्वकालसुखावहं पट्टिकाभिः पताकाभिर्विचित्राभिरलङ्कृतं स्रग्भिर्विचित्रमाल्याभिर्मञ्जूषिञ्चत् षडङ्घ्रिभिः। दुकूलक्षौमकौशेयैर्नानावस्त्रैर्विराजितम् उपर्युपरि विन्यस्तः निलयेषु पृथक् पृथक्
क्षिप्त हि काशिपविकान्तं पर्यङ्कव्यजनासनैः तत्र तत्रापि निक्षिप्तः नानाशिल्पोपशोभितं महामरकतस्थल्या जुष्टं विद्रुमवेदिभिः द्वासु विद्रुमदेहल्यां भातं वज्रकपाटवत् शिखरेष्वेन्द्रनीलेषु हेमकुम्भैरधिश्रितम् चक्षुष्मत्पद्मरागाग्रैर्वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैर्महाहैर्हेमतोरणैः हंसपारावतभ्रातैस्तत्र तत्र निकूजितं कृत्रिमान् मन्यमानैश्व नदीरुह्याधिरुह्य च विहारस्थान विश्राम सम्मेष प्राङ्गणाजिनैः यथोपजो संरचितैर्विस्मापनमिवात्मनः यदृग्गृहं तत्पश्यन्तीं नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञः प्रावोचत कर्दमः स्वयं निबध्यास्मिन् हृदे वीरु विमानमिदमारुह्य इदं शुक्लकृतं तीर्थ मासीसां व्यापकं नृणां सा तद्भर्तो समादाय वचकुवलयक्षणां सरजं बिभ्रति वाशो वेणीभूतां समूर्धजान् अङ्गं च मलपङ्केन संसन्नं सबलस्तनम् आविवेश सरस्वत्या सरः शिवजलाशयं शान्तः सारशिवेश्मस्ताय शतानि दशकन्यकाः सर्वाः किशोरवयसो ददर्शोत्पलगन्धया तां दृष्ट्वा सश्वत्थाय प्रोचो प्राञ्जलयस्त्रियः वयं कर्म करिस्तुभ्यं साधिनः करवाम किम् स्नानेन तां महार्हेण स्नापयित्वा मनस्विनीं दुकूले निर्मले नूत्ने ददूरस्यै च मानदाः भूषणानि परार्ध्यानि वरीयांसि द्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृताशवम् अथादर्शे स्वमात्मानं स्रग्बिणं विरजां वरं विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानितं स्नातं कृतशिरस्नानं सर्वाभरणभूषितं निष्कग्रीवं बलैनं कूजत काञ्चननूपुरं श्रोड्योरध्यसतया काञ्च्या काञ्चन्या बहुरत्नया हारेण च मारेण रोचकेन च भूषितं सुदता सुभ्रुवाश्लक्षणः स्निग्धपाङ्गेन चक्षुषा पद्मकोशस्पृदानीलैरलकैश्चलसन्मुखं यदा संस्मार ऋषभं मृषीणां द्वैतं पतिं तत्र चास्ते स श्रीभिर्यत्रास्ते स प्रजापतिः भर्तो पुरस्तादात्मानं स्त्रीशास्त्रावृतं तदा निशाम्य तद्युगगतिं संशयं प्रत्यपद्यत शतां कृतमलस्नानां विभ्राजन्तीमपूर्ववत् आत्मनो बिभ्रतिं रूपं संवेतारुचिरस्तनिं विद्याधरी सहस्रेण सेव्यमानं सुखाससं जातभावो विमानं तं दारोहयदमित्रहन् तस्मिन्न लुप्तमहिमा प्रिययानुरक्तो विद्याधरी विरूपचरणवपुर्विमाने बभ्राज उत्कच कुमुद गणवानपि ताराविरावृतैवोटुपतिर्नवस्थः तेनाष्टलोकपविहारकुलाचलेन्द्रै द्रोणीष्वनङ्गसखमारुतसौभगासु सिद्धिर्नुतोद्युधो निपातः शिवश्वनासु रेमे चिरं दनदवल्ललनावरूथि वैश्रम्भके शुरसने नन्दने पुष्पभद्रके मानसे चैत्ररात्रे च
सरे मे रामया रतः प्राजिष्णो नाभिमानेन कामगेन मयीयसा वैमानिका नत्यसेत चरं लोकान्यथानिलः किं दुरापादनं तेषां पुंसामुद्दामचेतसां जैराश्रितस्तीर्थपदश्चरणोऽभ्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्नीयावान् स्वसंस्थया बहुआश्चर्यं महायोगी स्वाश्रमाय न्यवर्तत विभज्य नवरात्मानं मानवीं सुरतोत्सुकां रामं निरमयन् रेमे वर्षपूगन्मुहूर्तवत् तस्मिन् विमानोत्कृष्टां शय्यां रतिकरीं श्रिता न चापुद्यत तं कालं पत्यापि चेन सङ्गता एवं योगानुभावेन दम्पत्युरममाणयोः शतं व्यतीयुः शरदः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्तां भावयन्नात्मनात्मविद् नोदाविदाय रूपं स्वं सर्वसङ्कल्पविद् विभुः अतः सा शिशुवे सद्यो देवहूति स्त्रिया प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्यो सती सती स्मयमाना विक्लवेन हृदयेन विधूयता लिखन्त्यधोमुखी भूमिं पदानखमणिश्रिया उवाच ललिताम्बा च निरुद्याश्रुकलां शनैः देवहूतिरुवाच सर्वं तद्भगवान् मह्यं मुपोवाह प्रतिश्रुतम् अथापि मे प्रपन्नाय अभयं दातुमर्हसि ब्रह्मं तु हि त्रिभिस्तुभ्यं विमृग्यापतयः समाः कश्चित् स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम् एतावतालं कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्ता परात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभयाय मे सङ्गो यः संसृतिर्हेतु रसत्सु पीतो धिया स एव साधु सुकृतो निसङ्गत्वाय कल्पते नेह यत्कर्मधर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो ईशः साहं भगवतो नूनं वञ्चिता मायया दृढं यत्त्वां विमुक्तिदं प्राप्य न मुमुक्षेय बन्धनात्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिल्योपाख्याने त्रयोविंशोऽध्यायः।